मंगलम पुंडरीकाक्ष मंगलाय तनोहरि। माचिस के बल जानु न बल्छ। हरि ओम स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु बृहदस्वामरुतः पृथिमातरः सुवञ्जावानो विदते कुजग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभित्राः। ढिलो भयो। के भयो? ढिलो भयो।